ஸ்ரீமன் நாராயணியம் தசகம் ஒன்பது பிரம்மண தபக புவன நிர்மிதிகி ச பிரமதேவன் தவமும் மூவுலக படைப்பும் ஸ்ரீஹரை நமக கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா स्थितः स कमलोद्भवः तव हि ना विपङ्केरुहे बुधौ उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृताननक। चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम् महार्णव विगूणितं कमलमेव तत् केवलम् विलोक्य तदुपाश्रयम् तव तनुन्तु नालोकयन् कयेश कमलोदरे महति निःसकायोह्यकम् कुत समजनीति चिन्तामगात् अमुष्यकि सरोरुक किमपि कारणम् सम्भवेत् इति स्म कृतनिश्चयस् सकलु नाल रन्ध्रा सयोगबलविद्यया समवरूढवान् प्रौढदीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवर मार्ग प्रयस्य शतवत्सरम् किमपि नैव सन्दृष्टवान् निवृत्य रे सुखनिषन्न एकाग्रदीके समाधि बलमाददे शतेन परिवत्सरैर् समाधिबन्धो लसत् विशदीकृतस् स खलु पद्मिनीसम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्ट परितुष्टर्भुजगभोगभागाश्रयं किरीटमुकुटोलस कटकहारकेयूरयो सुपरिवीत सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं गलतलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकर दर्शित प्रचुर श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्या दृशोः कुरुष्व दीयमाशु मे भुवन निर्मितौ कर्मटा इते द्रुखिन स्वगुणबं हि मा पाहि मां लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाणमदनुग्रहम् कुरु तपश्च भूयो विदे भवत्व किल सादने मयि च भक्तिरत्युत्कटेति उदीर्य गिरमाददाम् उदित चेत शतं कृतपास्ततः सखलु दिव्य दिव्यसंवत्सरान् अवाप्य च तपोबलम् मतिबलं च पूर्वादिकम् उदीक्ष्य किलकम् पयसि पङ्कजं वायुना भवद्बल विजृम्बितः पवनपातसी पीतवान् तवैव कृपया पुनः सरसि तेनैव सह प्रकल्प्य भुवनत्रयी प्रववृते प्रजा निर्मितौ तथाविधकृपाबरो गुरुमरुत्पुरादीश्वर त्वमाशु परिपाहि माम् गुरुदयोक्षितैरीक्षितैः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द